माँ को प्रणाम करो। बोलो जय माँ, जय माँ, जय भैरूनाथ, जय भैरूनाथ, कुलदेवी माता की जय हो, घर के देवताओं की जय हो। बोलिए जगत गुरुदेव की जय, गुरुदेव भगवान की जय हो, त्रिकालदर्शी पूज्य गुरुदेव की जय हो, अंतर्यामी पूज्य गुरुदेव की जय। देखो कितनी देर पकड़ सकते हो। अभी हाथ दुख रहा है क्या? जितनी देर पकड़ सकते हो पकड़ो। आपके लिए मैं संकल्प करता हूं, आप संकल्प सुनिए। ममोपात समस्त दुर्तक्षै बारा श्री परब्रह्म प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलयुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादि षष्टि संवत्सराणां मध्ये विश्वावसु नाम संवत्सरे दक्षिणायने शरदृतौ मार्गशीर्षमासे कृष्णपक्षे चतुर्थ्यां शुभतिथौ स्थिरवासरे मृगशीर्ष नक्षत्र संयुक्त शुभयोग शुभकर्ण एवं गण सकल विशेषेण विशिष्टायां अस्यां चतुर्थ्यां शुभतिथौ श्री पार्श्वनाथ स्वामी आज्ञा, चंद्रमौलीश्वर स्वामी महात्रिपुर सुंदरी माता आज्ञा, दक्षिणामूर्ति स्वामी आज्ञा अत्र उपस्थित समस्त भक्त जन कल्याणार्थं श्री भैरवनाथ स्वामी अनुग्रह प्रसादेन आशीर्वाद जयमंगल प्रसादेन सर्वमंगल प्राप्त्यर्थं अत्र दीप पूजा पूर्वकं श्री भैरव सहस्रनाम पठनं श्रवणं करिष्ये। ओम ह्रीं बटुकाय नमः, ओम ह्रीं कामदाय नमः, ओम ह्रीं नाथाय नमः, ओम ह्रीं नादप्रियाय नमः, ओम ह्रीं प्रभाकराय नमः, ओम ह्रीं भैरवाय नमः, ओम ह्रीं भीतिघ्ने नमः, ओम ह्रीं दर्भाय नमः, ओम ह्रीं गंधर्वाय नमः, ओम ह्रीं मीनकेतनाय नमः, ओम ह्रीं रुद्राय नमः, ओम ह्रीं भूतेशाय नमः, ओम ह्रीं भूतनाथाय नमः, ओम ह्रीं प्रजापतये नमः, ओम ह्रीं दयालवे नमः, ओम ह्रीं क्रूराय नमः, ओम ह्रीं ईशानाय नमः, ओम ह्रीं जनीशाय नमः, ओम ह्रीं लोकवल्लभाय नमः, ओम ह्रीं दैत्येश्वराय नमः, ओम ह्रीं वीराय नमः, ओम ह्रीं वीरवन्दिताय नमः, ओम ह्रीं दिवाकराय नमः, ओम ह्रीं बलिप्रियाय नमः, ओम ह्रीं सुरश्रेष्ठाय नमः, ओम ह्रीं कनिष्ठाय नमः, ओम ह्रीं कनिष्ठशिशवे नमः, ओम ह्रीं महाबलाय नमः, ओम ह्रीं महातेजसे नमः, ओम ह्रीं विद्यजिते नमः, ओम ह्रीं द्युतिवर्धनाय नमः, ओम ह्रीं तेजस्विने नमः, ओम ह्रीं वीर्यवते नमः, ओम ह्रीं वृद्धाय नमः, ओम ह्रीं विवृद्धाय नमः, ओम ह्रीं भूतनायकाय नमः, ओम ह्रीं बालाय नमः, ओम ह्रीं कपालाय नमः, ओम ह्रीं कामाय नमः, ओम ह्रीं विकामाय नमः, ओम ह्रीं काममर्दनाय नमः, ओम ह्रीं कालिकारमणाय नमः, ओम ह्रीं कालीनायकाय नमः, ओम ह्रीं कालिका प्रियाय नमः, ओम ह्रीं कालीसाय नमः, ओम ह्रीं कालिका कान्ताय नमः, ओम ह्रीं कालिकानन्दवर्धनाय नमः, ओम ह्रीं कालिका हृदयज्ञानाय नमः, ओम ह्रीं कालिकातनयाय नमः, ओम ह्रीं नयाय नमः, ओम ह्रीं खगेशाय नमः, ओम ह्रीं खेचराय नमः, ओम ह्रीं केटाय नमः, ओम ह्रीं विशिष्टाय नमः, ओम ह्रीं खेडकप्रियाय नमः, ओम ह्रीं कुमाराय नमः, ओम ह्रीं क्रोधनाय नमः, ओम ह्रीं काली प्रियाय नमः, ओम ह्रीं पर्वतरक्षकाय नमः, ओम ह्रीं गणेज्याय नमः, ओम ह्रीं गणपाय नमः, ओम ह्रीं गूढाय नमः, ओम ह्रीं गूढप्रायाय नमः, ओम ह्रीं गणेश्वराय नमः, ओम ह्रीं गणनाथाय नमः, ओम ह्रीं गणश्रेष्ठाय नमः, ओम ह्रीं गणमुख्याय नमः, ओम ह्रीं गणप्रियाय नमः, ओम ह्रीं घोरनाथाय नमः, ओम ह्रीं गणश्यामाय नमः, ओम ह्रीं गणमूर्तये नमः, ओम ह्रीं गणान्तकाय नमः, ओम ह्रीं चंपकाय नमः, ओम ह्रीं चिरंजीवाय नमः, ओम ह्रीं चारुवेशाय नमः, ओम ह्रीं चराचराय नमः, ओम ह्रीं चिन्त्याय नमः, ओम ह्रीं अचिन्त्य गुणाय नमः, ओम ह्रीं धीमते नमः, ओम ह्रीं सुसिद्धस्ताय नमः, ओम ह्रीं क्षितीश्वराय नमः, ओम ह्रीं छत्रिणे नमः, ओम ह्रीं छत्रपतये नमः, ओम ह्रीं छत्राय नमः, ओम ह्रीं छिन्ननासामनप्रियाय नमः, ओम ह्रीं छिन्नापाय नमः, ओम ह्रीं छिन्नसन्तापाय नमः, ओम ह्रीं छर्तिराय नमः, ओम ह्रीं छर्तिनान्दकाय नमः, ओम ह्रीं जेताय नमः, ओम ह्रीं जनाय नमः, ओम ह्रीं जिष्णवे नमः, ओम ह्रीं जटीशानाय नमः, ओम ह्रीं जनेश्वराय नमः, ओम ह्रीं जनकाय नमः, ओम ह्रीं जनसन्तोषाय नमः, ओम ह्रीं जनजाड्यविनाशनाय नमः, ओम ह्रीं जालन्धराय नमः, ओम ह्रीं जनप्र जनप्रस्थाय नमः ॐ ह्रीं जनाराध्याय नमः ॐ ह्रीं जनाध्यक्षाय नमः ॐ ह्रीं जनप्रियाय नमः ॐ ह्रीं जीवग्ने नमः ॐ ह्रीं जीवदाय नमः ॐ ह्रीं जन्तवे नमः ॐ ह्रीं जीवनाथाय नमः ॐ ह्रीं जलेश्वराय नमः ॐ ह्रीं जयदाय नमः ॐ ह्रीं जित्पराय नमः ॐ ह्रीं जिह्माय नमः ॐ ह्रीं जयश्रियाय नमः ॐ ह्रीं जयवर्धनाय नमः ॐ ह्रीं जयभूमये नमः ॐ ह्रीं जयकाराय नमः ॐ ह्रीं जयहेतवे नमः ॐ ह्रीं जयेश्वराय नमः ॐ ह्रीं जङ्कारकुदनन्दात्मने नमः ॐ ह्रीं जङ्कारहेतवे नमः ॐ ह्रीं आत्मभुवे नमः ॐ ह्रीं यज्ञोचरचरये नमः ॐ ह्रीं हरये नमः ॐ ह्रीं भर्त्रे नमः ॐ ह्रीं विभर्त्रे नमः ॐ ह्रीं भृत्यकेश्वराय नमः ॐ ह्रीं डीकारहृदयाय नमः ॐ ह्रीं आत्मने नमः ॐ ह्रीं डङ्केशाय नमः ॐ ह्रीं डङ्कनायकाय नमः ॐ ह्रीं डकारभुवे नमः ॐ ह्रीं अष्टरन्त्रेशाय नमः ॐ ह्रीं अष्टिरीशाय नमः ॐ ह्रीं डकुरपतये नमः ॐ ह्रीं डुण्डिने नमः ॐ ह्रीं डकाप्रियाय नमः ॐ ह्रीं बान्दाय नमः ॐ ह्रीं डुण्डिराजाय नमः ॐ ह्रीं निरन्तकाय नमः ॐ ह्रीं ताम्राय नमः ॐ ह्रीं तमीश्वराय नमः ॐ ह्रीं स्तोताय नमः ॐ ह्रीं तीर्थराजाय नमः ॐ ह्रीं तडित्प्रभवे नमः ॐ ह्रीं त्रयक्षकाय नमः ॐ ह्रीं रुक्षराय नमः ॐ ह्रीं स्तम्भाय नमः ॐ ह्रीं स्ताक्षकाय नमः ॐ ह्रीं स्तम्पटेश्वराय नमः ॐ ह्रीं स्थलजाय नमः ॐ ह्रीं स्थावराय नमः ॐ ह्रीं स्थात्रे नमः ॐ ह्रीं स्थिरबुद्धये नमः ॐ ह्रीं स्थिरेन्द्रियाय नमः ॐ ह्रीं स्थिरज्ञाताय नमः ॐ ह्रीं स्थिरप्रीतये नमः ॐ ह्रीं स्थिराय नमः ॐ ह्रीं स्थिताय नमः ॐ ह्रीं स्थिरराजे नमः ॐ ह्रीं धामाय नमः ॐ ह्रीं दामोदराय नमः ॐ ह्रीं दम्बाय नमः ॐ ह्रीं दाडिमी कुसुमप्रियाय नमः ॐ ह्रीं दरिद्रग्ने नमः ॐ ह्रीं धमिने नमः ॐ ह्रीं दिव्याय नमः ॐ ह्रीं दिव्यदेहाय नमः ॐ ह्रीं दिव प्रभवे नमः ॐ ह्रीं दिनकराय नमः ॐ ह्रीं दीक्षाकाराय नमः ॐ ह्रीं दिवानाथाय नमः ॐ ह्रीं दिवशेषाय नमः ॐ ह्रीं दिवाकराय नमः ॐ ह्रीं दीर्घश्रेये नमः ॐ ह्रीं तलज्योतिषे नमः ॐ ह्रीं तलसाय नमः ॐ ह्रीं तलसुन्दराय नमः ॐ ह्रीं दलप्रियाय नमः ॐ ह्रीं दलभासाय नमः ॐ ह्रीं दलपूज्याय नमः ॐ ह्रीं दलश्रेष्ठाय नमः ॐ ह्रीं दलप्रभवे नमः ॐ ह्रीं दलकान्तये नमः ॐ ह्रीं दलाकाराय नमः ॐ ह्रीं दलसेव्याय नमः ॐ ह्रीं दलार्चिताय नमः ॐ ह्रीं दीर्घभागवे नमः ॐ ह्रीं दलश्रेष्ठाय नमः ॐ ह्रीं दललुप्ताय नमः ॐ ह्रीं दलाकृते नमः ॐ ह्रीं दानवश्याय नमः ॐ ह्रीं दानवेशाय नमः ॐ ह्रीं दयाचिन्तवे नमः ॐ ह्रीं दयालवे नमः ॐ ह्रीं दीनवल्लभाय नमः ॐ ह्रीं धनदाय नमः ॐ ह्रीं धनेशाय नमः ॐ ह्रीं धर्माय नमः ॐ ह्रीं धनराजाय नमः ॐ ह्रीं धनप्रभवे नमः ॐ ह्रीं धनप्रियाय नमः ॐ ह्रीं धनप्रदाय नमः ॐ ह्रीं धनाध्यक्षाय नमः ॐ ह्रीं धनमान्याय नमः ॐ ह्रीं धनञ्जयाय नमः ॐ ह्रीं धीवराय नमः ॐ ह्रीं धातुकाय नमः ॐ ह्रीं धात्रे नमः ॐ ह्रीं ध्रुवाय नमः ॐ ह्रीं धूम्राय नमः ॐ ह्रीं धूमलवर्धनाय नमः ॐ ह्रीं धूमच्छपये नमः ॐ ह्रीं धनाय नमः ॐ ह्रीं धनिष्ठाय नमः ॐ ह्रीं धवलछत्राय नमः ॐ ह्रीं धनकाम्याय नमः ॐ ह्रीं धनेश्वराय नमः ॐ ह्रीं धीराय नमः ॐ ह्रीं धीरधाराय नमः ॐ ह्रीं धेनवे नमः ॐ ह्रीं धीरेशाय नमः ॐ ह्रीं धरणिप्रभवे नमः ॐ ह्रीं धराधीशाय नमः ॐ ह्रीं धारनाथाय नमः ॐ ह्रीं धरणीनाथाय नमः ॐ ह्रीं धरणीनायकाय नमः ॐ ह्रीं धराकान्ताय नमः ॐ ह्रीं धराबालाय नमः ॐ ह्रीं धरणीजनवल्लभाय नमः ॐ ह्रीं धनरणीप्रदे नमः ॐ ह्रीं धरणीप्रियाय नमः ॐ ह्रीं धराधराय नमः ॐ ह्रीं धराय नमः ॐ ह्रीं धृष्णाय नमः ॐ ह्रीं धृतराष्ट्राय नमः ॐ ह्रीं धनीश्वराय नमः ॐ ह्रीं नारदाय नमः ॐ ह्रीं नृताय नमः ॐ ह्रीं नेताय नमः ॐ ह्रीं नीतिपूज्याय नमः ॐ ह्रीं नतिपूज्याय नमः ॐ ह्रीं नतिप्रभवे नमः ॐ ह्रीं नीतिलभ्याय नमः ॐ ह्रीं नदीष्णाय नमः ॐ ह्रीं नतिलब्धाय नमः ॐ ह्रीं नतीश्वराय नमः ॐ ह्रीं पार्थिवाय नमः ॐ ह्रीं पाण्डवाय नमः ॐ ह्रीं पार्थसम्पूज्याय नमः ॐ ह्रीं पादोदाय नमः ॐ ह्रीं प्राणदाय नमः ॐ ह्रीं पार्थप्राणदाय नमः ॐ ह्रीं पृथवे नमः ॐ पुराणाय नमः ॐ ह्रीं भारताय नमः ॐ ह्रीं बान्धाय नमः ॐ पाञ्चालाय नमः ॐ पावकाय नमः ॐ प्रभवे नमः ॐ पृथ्वीशाय नमः ॐ प्रदाशूनवे नमः ॐ पृथ्वी प्रत्यकेश्वराय नमः ॐ पूर्वाय नमः ॐ शूरपतये नमः ॐ श्रेयसे नमः ॐ प्रीतिदाय नमः ॐ कीर्तिवर्धनाय नमः ॐ पार्वतीशाय नमः ॐ परेशानाय नमः ॐ पार्वती हृदयप्रियाय नमः ॐ पार्वतीरमणाय नमः ॐ भूताय नमः ॐ पवित्राय नमः ॐ पापनाशाय नमः ॐ पात्रिणे नमः ॐ पात्राणि सन्तुष्टाय नमः ॐ परितुष्टाय नमः ॐ पुंसे नमः ॐ प्रियाय नमः ॐ परमेशाय नमः ॐ पर्वताधीशाय नमः ॐ पर्वतनायकात्मजाय नमः ॐ फाल्गुनाय नमः ॐ फल्गुनाय नमः ॐ फणानाथाय नमः ॐ फणीशाय नमः ॐ फणरक्षकाय नमः ॐ फणीपतये नमः ॐ फणीशानाय नमः ॐ फणराजाय नमः ॐ फणालिन्दाय नमः ॐ फणाकृते नमः ॐ बलभद्राय नमः ॐ बलिने नमः ॐ बलधिये नमः ॐ बलवर्धनाय नमः ॐ बलवर्धकाय नमः ॐ बलप्राणाय नमः ॐ बलाधीशाय नमः ॐ बलप्राणाय नमः ॐ बलिदानप्रियङ्कराय नमः ॐ बलिराजाय नमः ॐ बलिप्राणाय नमः ॐ बलिनाथाय नमः ॐ बलिप्रभवे नमः ॐ बलियाय नमः ॐ बलाय नमः ॐ बलीशाय नमः ॐ बालकाय नमः ॐ प्रियदर्शनाय नमः ॐ भद्रिणे नमः ॐ भद्रप्रियाय नमः ॐ भीमाय नमः ॐ भीमसेनाय नमः ॐ भयङ्कराय नमः ॐ भव्ययाय नमः ॐ भव्यप्रियाय नमः ॐ भूतपतये नमः ॐ भूतविनाशकाय नमः ॐ भूतेशाय नमः ॐ भूतिदाय नमः बम वर्गाय नमः बम भूतभव्याय नमः बम भवेश्वराय नमः बम भवानीशाय नमः बम भवानी नायकाय नमः बम भवाय नमः बम अकाराय नमः बम माधवाय नमः बम मानिने नमः बम मीनकेतवे नमः बम महेश्वराय नमः बम महर्षये नमः बम मदनाय नमः बम मंदाय नमः बम मिथुनेशाय नमः बम अमराधिपाय नमः बम मरीचये नमः बम मंजये नमः बम मंजुलाय नमः बम मोहाय नमः बम मोहग्ने नमः बम मोहमर्दनाय नमः बम मोहकाय नमः बम मोहनाय नमः बम मेधाप्रियाय नमः बम मोहविनाशनाय नमः बम महिपतये नमः बम महेशानाय नमः बम महिराजाय नमः बम मनोहराय नमः बम महेश्वराय नमः बम महीश्वराय नमः बम महीपालाय नमः बम महीनाथाय नमः बम महीप्रियाय नमः बम महधराय नमः बम महादेवाय नमः बम महीशानाय नमः बम मनुराजाय नमः बम मनुप्रियाय नमः बम मौनिने नमः बम मौनधराय नमः बम मेधाय नमः बम मंदराय नमः बम अतिवर्धनाय नमः बम अतिदाय नमः बम मंदराय नमः बम मंत्राय नमः बम मंत्रीशाय नमः बम मंत्रनायकाय नमः बम मेधाविने नमः बम मानदाय नमः बम मानिने नमः बम मानग्ने नमः बम मानमर्दनाय नमः बम मीनकाय नमः बम मकराधीशाय नमः बम मधुराय नमः बम मकराय नमः बम मणिरञ्जिताय नमः बम मणिरम्बाय नमः बम मणिभ्रात्रे नमः बम मणिमण्डलमण्डिताय नमः बम मंत्रिणे नमः बम मंत्रदाय नमः बम मुक्ताय नमः बम मोक्षदाय नमः बम मोक्षवल्लभाय नमः बम मल्लाय नमः बम मल्लप्रियाय नमः बम मल्लकाय नमः बम मेलनप्रभाय नमः बम मल्लिकामालाधराय नमः बम मल्लिकागन्धरमणाय नमः बम मालतीशाय नमः बम मालती कुसुमप्रियाय नमः बम महानाथाय नमः बम महाधीशाय नमः बम मोहमूर्तये नमः बम महेश्वराय नमः बम मूलाभाय नमः बम मूलग्ने नमः बम मूलाय नमः बम मूलदाय नमः बम मूलसम्भवाय नमः बम माणिक्यरोचिसे नमः बम सम्मुक्ताय नमः बम मणिगूढाय नमः बम मणिप्रियाय नमः बम मुकुन्दाय नमः बम मदनाय नमः बम मंदाय नमः बम मंदमंत्राय नमः बम मनुप्रभवे नमः बम मनस्ताय नमः बम मेनकाधीशाय नमः बम मेनका प्रियदर्शनाय नमः बम यामाय नमः बम अयामाय नमः बम यामलाय नमः बम यमिदेवाय नमः बम यादवाय नमः बम यदुनायकाय नमः बम याचकाय नमः बम यज्ञाय नमः बम यज्ञाय नमः बम यज्ञवर्धनाय नमः बम रमापतये नमः बम रमाधीशाय नमः बम रमेशाय नमः बम रामवल्लभाय नमः बम रमानाथाय नमः बम रमाकान्ताय नमः बम रमेश्वराय नमः बम रेवतीरमणाय नमः बम रामाय नमः बम रामनन्दनाय नमः बम रम्यमूर्तये नमः बम रतीशानाय नमः बम रागाय नायकाय नमः बम रवये नमः बम लक्ष्मीधराय नमः बम ललज्जिह्वाय नमः बम लक्ष्मीजीव बीजजप्याय नमः बम लम्पटाय नमः बम लम्बराजेशाय नमः बम लम्बोदराय नमः बम लकारभुवे नमः बम वामवल्लभाय नमः बम वन्द्याय नमः बम वनमालिने नमः बम वनेश्वराय नमः बम वनस्थाय नमः बम वनकाय नमः बम विन्द्याय नमः बम विन्द्यराजाय नमः बम वनाभयाय नमः बम वनचराय नमः बम वनाधीशाय नमः बम वनमाला विभूषणाय नमः बम वेणुप्रियाय नमः बम वनाकाराय नमः बम वनाराध्याय नमः बम वनप्रभवे नमः बम सम्भवे नमः बम शङ्कर सन्तुष्टाय नमः बम सम्परारये नमः बम सराचनाय नमः बम सनातनाय नमः बम सबरिप्रणदाय नमः बम चालाय नमः बम शिलिमुखध्वनिप्रियाय नमः बम सकुलाय नमः बम सल्लकाय नमः बम शीलाय नमः बम शीकराय नमः बम शीलाय नमः बम शीलशीलिने नमः बम शनीश्वराय नमः बम सिद्धाय नमः बम सिद्धिकराय नमः बम साध्याय नमः सिद्धभुवे नमः बम सिद्धभावनाय नमः बम सिद्धान्तवल्लभाय नमः बम सिन्धवे नमः बम सिन्धुधीरनिसेवकाय नमः बम सिन्धुपतये नमः बम सुराधीशाय नमः बम सरेधीराय नमः बम सरसीरोलोचनाय नमः बम सरित्पतये नमः बम सरित्संस्थाय नमः बम सरधराय नमः बम सिन्धवे नमः बम सरोवरे नमः बम सख्ये नमः बम वीरपतये नमः बम सुताय नमः बम सचेतसे नमः बम सत्पतये नमः बम सतिताय नमः बम सिन्धुराज सदा पूजिताय नमः बम सदा शिवाय नमः बम सदां पतये नमः बम सतीशाय नमः बम सदनाय नमः बम सुरसेव्यमानाय नमः बम सतीपतये नमः बम सूर्याय नमः बम सूर्यपतये नमः बम सेव्याय नमः बम सेवाप्रियाय नमः बम सनातनाय नमः बम सतीशाय नमः बम सचिनाथाय नमः बम सतीसेव्याय नमः बम सतीरताय नमः बम सतीप्राणाय नमः बम सतीनाथाय नमः बम सतीश्वराय नमः बम सिद्धराजाय नमः बम सिद्धितुष्टाय नमः बम सचिवाय नमः बम सभ्यभागणाय नमः बम सतीनायकाय नमः बम सन्तुष्टाय नमः बम सभ्यशासिने नमः बम सुमन्तकाय नमः बम सच्चित्ताय नमः बम सर्वसन्तोषाय नमः बम सर्वारामाय नमः बम सुसिद्धिदाय नमः बम सर्वाराध्याय नमः बम सचिवाक्याय नमः बम सागराय नमः बम सकराय नमः बम सार्थाय नमः बम समुद्राय नमः बम सर्वप्रियदर्शनाय नमः बम समुद्रेशाय नमः बम सर्वमूर्तिस्वरूपमाय नमः बम सरोनाथाय नमः बम सरसाज सरसीदलदाकाराय नमः बों सरसीदार्चिताय नमः बों सरमुद्रिकाय नमः बों समुद्रात्मने नमः बों सेव्यमानाय नमः बों सुरेश्वराय नमः बों सुरसेव्याय नमः बों श्रेयसानाय नमः बों सुरनाथाय नमः बों सुरार्चिताय नमः बों सुराध्यक्षाय नमः बों सुराराध्याय नमः बों सुरवन्द्यविचारदाय नमः बों सुरश्रेष्ठाय नमः बों सुरप्रियाय नमः बों सुरासिन्धुनिवासिने नमः बों सुधाप्रिये नमः बों सुधाधीशाय नमः बों सुधाराध्याय नमः बों सुधापते नमः बों सर्वनाथाय नमः बों सुधाभूताय नमः बों सुधासागर सेविताय नमः बों हाटकाय नमः बों हीरकाय नमः बों हन्त्रे नमः बों हलाप्रियाय नमः बों यव्यवागणाय नमः बों हरिद्रापाय नमः बों हरिद्रा समर्थनाय नमः बों हेतिराजाय नमः बों हेतवे नमः बों हरये नमः बों हरदात्रे नमः बों हरिनाथाय नमः बों हरिप्रियाय नमः बों हरिपूज्याय नमः बों हरिप्राणाय नमः बों हरहृष्टाय नमः बों हरीन्द्रकाय नमः बों हरीशाय नमः बों अंत्रुकाय नमः बों हीराय नमः बों हरिनामपरायणाय नमः बों हरिमुक्ताय नमः बों हरिरम्याय नमः बों हरदासाय नमः बों हरीश्वराय नमः बों हराय नमः बों हरिपतये नमः बों हराय नमः बों हरिणीसिद्धहारकाय नमः बों हिताय नमः बों हरप्राणाय नमः बों हरिभागनाय नमः बों हंसभागनाय नमः बों हासाय नमः बों हासप्रियाय नमः बों हुं हुं मन्त्रप्रियाय नमः बों हरिहराय नमः बों मुतवाहनाय नमः बों उदासनाय नमः बों मलिने नमः बों मक्काय नमः बों हलाय नमः बों मलायुधाय नमः बों हलाकाय नमः बों मलीशानाय नमः बों मलिपूज्याय नमः बों मलिप्रियाय नमः बों हरपुत्राय नमः बों हरोत्साहाय नमः बों हरसूनवे नमः बों हरात्मजाय नमः बों हरबन्धवे नमः बों हराधीशाय नमः बों हरान्तकाय नमः बों हरकृते नमः बों हरप्राणाय नमः बों हरमान्याय नमः बों हरवैरिविनाशनाय नमः बों हरशत्रुहराय नमः बों हररूपधराय नमः बों हुङ्काराय नमः बों हरणिप्रियाय नमः बों हटाकेशाय नमः बों हटेशानाय नमः बों हटकप्रियदर्शनाय नमः बों हटकप्राणाय नमः बों हटकभूषणभूषकाय नमः बों हेतिदाय नमः बों हेतिधरपूजिताय नमः बों हंसाय नमः बों हंसगतये नमः बों हंसमन्त्ररूपाय नमः बों हंसीपतये नमः बों हरोन्मत्ताय नमः बों हंसीसाय नमः बों हरवल्लभाय नमः बों हरपुष्पप्रभाय नमः बों हंसीप्रियाय नमः बों हंसीविलासकाय नमः बों हरबीजरताय नमः बों हरिणे नमः बों हरिताय नमः बों हरिताम्बतये नमः बों हरित्प्रभवे नमः बों हरित्बालाय नमः बों हरितन्त्रनायकाय नमः बों हरिदीशाय नमः बों हरित्प्राणाय नमः बों हरिप्रियप्रियाय नमः बों हिताय नमः बों हेरम्बाय नमः बों कृतिकुताय नमः बों हेरम्बानन्दाय नमः बों कृते नमः बों हटिने नमः बों हेरम्बप्राणसम्मर्त्रे नमः बों हेरम्बहृदयप्रियाय नमः बों क्षमापते नमः बों शनाय नमः बों शान्ताय नमः बों सुरतराय नमः बों क्षितीश्वराय नमः बों क्षितीशाय नमः बों क्षितिप्रदे नमः बों क्षीणाय नमः बों क्षितिबालाय नमः बों क्षितिप्रभवे नमः बों क्षितीशानाय नमः बों क्षितिप्राणाय नमः बों क्षिनायकसत्प्रियाय नमः बों क्षितिराजाय नमः बों क्षणाधीशाय नमः बों क्षणपतये नमः बों क्षणेश्वराय नमः बों क्षणप्रियाय नमः बों क्षमानाथाय नमः बों क्षणतानायकप्रियाय नमः बों क्षणिकाय नमः बों क्षणताधीशाय नमः बों क्षणताप्रणदाय नमः बों क्षमिने नमः बों क्षमाय नमः बों क्षोणीपतये नमः बों क्षोभाय नमः बों क्षोभकारिणे नमः बों क्षमाप्रियाय नमः बों क्षमाशीलाय नमः बों क्षमारूपाय नमः बों क्षमामण्डलमण्डिताय नमः बों क्षमानाथाय नमः बों क्षमाद्राय नमः बों क्षमाकारिणे नमः बों क्षेमाय नमः बों क्षीणरजाय नमः बों क्षीत्रबाणविचारदाय नमः बों क्षीत्रेशनाय नमः बों क्षीणयाराय नमः बों क्षीरबाणगतत्प्राय नमः बों क्षीरसायिने नमः बों शनेशनाय नमः बों क्षोणीप्रभे नमः बों शरतोस्पाय नमः बों क्षेमङ्कराय नमः बों क्षमालुप्ताय नमः बों क्षमाशास्त्रविचारदाय नमः बों क्षमीश्वराय नमः बों क्षमाकामाय नमः बों क्षमाहृदयमण्डनाय नमः बों नीलाद्रिरुचिरवेचाय नमः बों नीलपर्वतसन्निभाय नमः बों नीलमणिप्रभारम्याय नमः बों नीलभूषणभूषिताय नमः बों नीलवर्णाय नमः बों नीलपर्वे नमः बों मुण्डमालाविभूषिताय नमः बों मुण्डस्थाय नमः बों मुण्डसन्तुष्टाय नमः बों मुण्डमालाधराय नमः बों नभाय नमः बों दिग्भाससे नमः बों दिगाकाराय नमः बों दिगम्बरवरप्रदाय नमः बों दिगम्बरीशाय नमः बों आनन्दिने नमः बों दिग्बन्धनाय नमः बों दिगम्बरतनुद्भवाय नमः बों पिङ्गलैकजटाय नमः बों दृष्टाय नमः बों डमरूवादनप्रियाय नमः बों श्रेणीकराय नमः बों श्रेणीसाय नमः बों खड्गधृते नमः बों खड्गपालकाय नमः बों शूलहस्ताय नमः बों मतङ्गाभाय नमः बों मातङ्गोत्सवसुन्दराय नमः बों अभयङ्कराय नमः बों उर्वाङ्गाय नमः बों लङ्कापतिविनाशनाय नमः बों विनायकाय नमः बों नकासाय नमः बों नगेशाय नमः बों नागमण्डलमण्डिताय नमः बों नागकाराय नमः बों नगाधीशाय नमः बों नगसायिने नमः बों नगप्रियाय नमः बों घटोत्सवाय नमः बों घटाकाराय नमः बों घण्टावाद्यसारदाय नमः बों कपालपाणये नमः बों बम्बेशाय नमः बों कपालसनातनाय नमः बों पद्मपाणये नमः बों करालास्याय नमः बों त्रिनेत्राय नमः बों नागवल्लभाय नमः बों किङ्किणीजालसन्तुष्टाय नमः बों जनेशाय नमः बों जनेकाय नमः बों अपमृत्युहराय नमः बों मायामोहमूलविनाशकाय नमः बों आयुधाय नमः बों कमलानाथाय नमः बों कमलाकान्त। कान्तवल्लभाय नमः बम राज्यदाय नमः बम राजराजेशाय नमः बम राजीवाय नमः बम शोभनाय नमः बम डाकिनी नायकाय नमः बम नित्याय नमः बम नित्यधर्मपरायणाय नमः बम डाकिनी हृदयाय नमः बम ज्ञानिने नमः बम डाकिनी देहनायकाय नमः बम डाकिनी प्राणदाय नमः बम सिद्धाय नमः बम सद्देय चरिताय नमः बम विभवे नमः बम हेरमप्रायाय नमः बम हिमेशानाय नमः बम हिमानी प्रियदर्शनाय नमः बम हेमदाय नमः बम मर्मदाय नमः बम नामिने नमः बम नामधेयाय नमः बम नकात्मजाय नमः बम वैकुंठाय नमः बम वासुकी प्राणाय नमः बम वासुकी कंठभूषणाय नमः बम कुंडलीसाय नमः बम मकध्वंसिने नमः बम महाराजाय नमः बम महाकाराय नमः बम महाधीशाय नमः बम मकमाला विभूषणाय नमः बम अंबिका वल्लभाय नमः बम वाणीपति विचारदाय नमः बम वाणीसाय नमः बम वाच प्राणाय नमः बम वचस्थाय नमः बम वचन प्रियाय नमः बम वेलाद्राय नमः बम दिशामीशाय नमः बम दिग्नागाय नमः बम दिगीश्वराय नमः बम दूर्वा प्रियाय नमः बम दुराराध्याय नमः बम दारिद्र्य भयभंजनाय नमः बम क्षमातर्क्याय नमः बम तर्क प्रियाय नमः बम तर्क्याय नमः बम वितर्क्याय नमः बम तर्कवल्लभाय नमः बम तर्कसिद्धाय नमः बम सिद्धात्मने नमः बम सिद्धदेहाय नमः बम गृहासाय नमः बम गृहगर्भाय नमः बम गृहेशनाय नमः बम गन्धाय नमः बम गन्धिने नमः बम विचारदाय नमः बम मंगलाय नमः बम मंगलकाराय नमः बम मंगलवाद्यबाधकाय नमः बम मंगलेशाय नमः बम विमानस्थाय नमः बम विमानाय नमः बम एकनायकाय नमः बम बुधेशाय नमः बम विबुधाधीशाय नमः बम बुधभाराय नमः बम बुधाकराय नमः बम बुधनाथाय नमः बम बुधप्रीताय नमः बम बुधवन्द्याय नमः बम बुधादीपाय नमः बम बुधचित्ताय नमः बम बुधप्राणाय नमः बम बुधप्रियाय नमः बम बुधाय नमः बम बुद्धाय नमः बम सोमाय नमः बम सोमसमाकाराय नमः बम सोमपाय नमः बम सोमनायकाय नमः बम सोमप्रियाय नमः बम सोमसिद्धाय नमः बम सोमेश्वराय नमः बम मनोरूपाय नमः बम प्राणरूपाय नमः बम प्राणकाय नमः बम कामदाय नमः बम कामग्ने नमः बम बौद्धकामना फलदाय नमः बम अतिरूपाय नमः बम त्रिदशाय नमः बम दशराद्रीशाय नमः बम दशानन विनाशकाय नमः बम लक्ष्मणाय नमः बम लक्ष्य संपर्त्रे नमः बम लक्ष्य संख्याय नमः बम मनप्रियाय नमः बम विभावसवे नमः बम नवेशनाय नमः बम त्रिलोकनायकाय नमः बम नगजाप्रियाय नमः बम नलकान्ते नमः बम नलोत्साहाय नमः बम नरदेवताय नमः बम नराकृते नमः बम नरपतये नमः बम नरेशनाय नमः बम नारायणाय नमः बम नरेश्वराय नमः बम अनिलाय नमः बम मारुताय नमः बम मांसाय नमः बम मांसैकरससेविताय नमः बम मरीचय नमः बम अमरेशनाय नमः बम मागधाय नमः बम मगधप्रभवे नमः बम सुंदरी सेविकाय नमः बम द्वारिणे नमः बम द्वारदेश निवासनाय नमः बम देवकी गर्भसंजाताय नमः बम देवकी सेवकाय नमः बम गुह्ये नमः बम बृहस्पते नमः बम कवये नमः बम शुक्राय नमः बम शारदा साधक प्रियाय नमः बम शारदा साधक प्राणाय नमः बम शारदा सेवकोत्सुकाय नमः बम शारदा साधक श्रेष्ठाय नमः बम वीतरागाय नमः बम गजप्रभवे नमः बम मोदकादानचम्परीताय नमः बम मोदकामोदाय नमः बम मोदिताय नमः बम आमोदिताय नमः बम आनन्दाय नमः बम नन्दाय नमः बम नन्दिकेशाय नमः बम नतेश्वराय नमः बम नन्दिप्रियाय नमः बम नदीनाथाय नमः बम नदीधीररुहवे नमः बम तपनाय नमः बम तपानाय नमः बम तप्त्रे नमः बम तापग्ने नमः बम तापकारकाय नमः बम पतंगाय नमः बम गोमुखाय नमः बम गौराय नमः बम गोपालाय नमः बम गोपवर्धनाय नमः बम गोपतये नमः बम गोपसंमर्त्रे नमः बम गोविन्दैकप्रियाय नमः बम अतिकाय नमः बम गर्भिष्ठाय नमः बम गुणरम्भाय नमः बम गुणचिन्तमे नमः बम गुरुप्रियाय नमः बम गुणपूज्याय नमः बम गुणोपेताय नमः बम गुणभात्याय नमः बम गुणोत्सुकाय नमः बम गुणिने नमः बम केवलाय नमः बम गर्भाय नमः बम सुगर्भाय नमः बम गर्भरक्षकाय नमः बम गंभीराय नमः बम तारकाय नमः बम धर्त्रे नमः बम विधर्त्रे नमः बम धर्मपालकाय नमः बम जगदीशाय नमः बम जगन्मित्राय नमः बम जगजाड्यविनाशकाय नमः बम जगत्कर्त्रे नमः बम जगद्धात्रे नमः बम जगत्प्रभवे नमः बम जगद्धाताय नमः बम जगद्भोक्ताय नमः बम जगज्जीवनाय नमः बम जीनानाय नमः बम मालती पुष्पसंप्रीताय नमः बम मालती कुसुमोत्सवाय नमः बम मालती कुसुमप्रभवे नमः बम मालती कुसुमकाराय नमः बम रसालमञ्जरी रम्याय नमः बम रसालगन्धनिषेविताय नमः बम रसालमञ्जरी लुप्ताय नमः बम रसालतरुवल्लभाय नमः बम रसालतरुवासिने नमः बम रसालफलसुन्दराय नमः बम रसाल रस संतुष्टाय नमः बम रसाल रसालयाय नमः बम खेतकी प्राणनाशनाय नमः बम गर्धस्थाय नमः बम गर्धगंभीराय नमः बम गर्धदेशाय नमः बम गर्धनायकाय नमः बम गर्धकेशोदिदयाय नमः बम गर्धस्थाय नमः बम गर्धधीर निवासिने नमः बम गणसेव्याय नमः बम गणाध्यक्षाय नमः बम गणराजाय नमः बम गणाभाय नमः बम आनंद भैरवाय नमः बम अष्ट भैरवाय नमः बम भीरवे नमः बम भैरवेशाय नमः बम रुरु भैरवाय नमः बम भगाय नमः बम सुब्रह्मण्य भैरवनाम्ने नमः बम श्री भैरवाय नमः बों भूतन भावनाय नमः बों भैरवी तनयाय नमः बों देवी पुत्राय नमः बों पार्वत सन्निभाय नमः बों मांसप्रियाय नमः बों मधुप्राणाय नमः बों मधुमांसमहेत्सवाय नमः बों मधुपाय नमः बों मधुपश्रेष्ठाय नमः बों मधुबाण सतारताय नमः। बोलिए सब ओम। अच्छे आवाज से बोलना। अभी मैं इतनी देर बोला तो आप एक शब्द नहीं बोले। हाँ, अच्छे से बोलो ढंग से। ओम स्वानध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो भैरव प्रचोदयात् सूर्य चंद्र भौम बुध गुरु शुक्र शनि राहु केतु रूप धारिणम मम आत्म भक्ति श्री भैरव स्वामिने नमोस्तुते नमो नमः मम सर्व ग्रह दोष पीड़ा विघ्न संकट निवारणम कुरु कुरु भैरवने भैरवदेवा कृपा आशीर्वादम देहि देहि कुरु कुरु स्वाहा स्वाहा। बोलो मेरे सभी ग्रह पीड़ा ग्रहों के राशि के नक्षत्रों के अधिष्ठाता भगवान भैरवनाथ प्रभु की कृपा से सभी दोष हुम फट स्वाहा हुम फट स्वाहा। सभी दोष क्या हो गए? सब आहुति हो गए। अभी सुनो एक बात, किन किन के पास पत्ते की थालियां हैं या प्लास्टिक की है, वो सब अपनी थाली यहीं रख देना। किन किन को थाली यहीं रख देना है, वो लोग अपनी थाली को पूर्वमुखी रखना है। कैसे रखना है? पूर्वमुखी। अभी मैं बोलूं तब रखना, पड़ोसी की साड़ी मत जला देना। इधर पूर्वमुख है, आपकी बत्ती उधर जलनी चाहिए। अभी तो सामने इसलिए किया कि यहाँ भैरव जी है, तो आपने पूरा भैरव जी।